ओम नमो ब्रह्मणे तुभ्यं कामाय च महात्मने नमस्तेस्तु निमेषाय त्रुटये च नमोस्तु ते लवाय च नमस्तुभ्यं नमस्तेस्तु क्षणाय च नमो नमस्ते काष्ठाय यै कलायै ते नमोस्तु ते नाडिकायै सुसूक्ष्मायै मुहूर्ताय नमो नमः नमो निशाभ्यः पुण्येभ्यो दिवसेभ्यश्च नित्यशः पक्षाभ्यां चाथ मासेभ्यो ऋतुभ्यः षडभ्य एव च अयनाभ्यां च पंचमेभ्यो संवत्सरेभ्यश्च सर्वदा नमः कृतयुगादिभ्यो ग्रहेभ्यश्च नमो नमः अष्टाविंशति शंखेभ्यो नक्षत्रेभ्यो नमो नमः राशिभ्यः करणेभ्यश्च व्यतिप्यातेभ्य एव च प्रतिवर्षाधिपेभ्यश्च विज्ञातेभ्यो नमो सदा नमोस्तु कूलनागेभ्यः सानुयात्रेभ्यो एव च नमोस्तु सर्वदिग्भ्यश्च दिक्पालेभ्यो नमो नमः नमः चतुर्दशभ्यश्च मनुभ्यस्तु नमो नमः नमः पुरन्दरेभ्यश्च तत्संख्येभ्यो नमो नमः पंचाशते नमो नित्यं दक्षकन्याभ्य एव च नमो नित्यै सुभद्रायै जयायै चाथ सर्वदा सुशास्त्राय नमस्तुभ्यं सर्वाश्रजनकाय च नमस्ते बहुपुत्राय पत्नीभिः सहिताय च नमो बुद्ध्यै तथा वृद्ध्यै निद्रायै धनदाय च नमः कुबेरपुत्राय गुह्यकस्वामिने नमः नमोस्तु शङ्खपद्माभ्यां निधिभ्या मदनित्यसः भद्रकाल्यै नमस्तुभ्यं सुरभ्यै च नमो नमः वेदांग वेदांत विद्यासंस्थेभ्य एव च नागयक्षसुपर्णेभ्यो नमोस्तु गरुडाय च सप्तभ्यश्च समुद्रेभ्य सागरेभ्यश्च सर्वदा उत्तरेभ्य कुरुभ्यश्च नमो मेरुगताय च भद्राश्चक्रेतु मालाभ्यां नमः सर्वत्र सर्वदा इलावृत्ताय च नमो परिवर्षाय चैव हि नमः किं पुरुषेभ्यश्च भारतीय नमो नमः नमो भारतभेदेभ्यो महद्भ्यश्चाथ सर्वदा पातालेभ्यश्च नरकेभ्यो नमो नमः कालाग्निरुद्रशैवाभ्यां हरये क्रोधरूपिणे सप्तभ्यस्त्वथ लोकेभ्यो महाभूतेभ्य एव च नमः संबुद्धये चैव नमः प्रकृते तथा पुरुषायाभिमानाय नमस्त्वव्यक्तमूर्तये हिमवत् प्रमुखेभ्यश्च पर्वतेभ्यो नमस्त्वथ पौराणिभ्यश्च गंगाभ्य सप्तभ्यश्च नमो नमः नमोस्त्वादिमुनिभ्यश्च सप्तभ्यश्चाथ सर्वदा नमोस्तु पुष्करादिभ्य तीर्थेभ्यश्च पुनः पुनः निम्नगाम्यो नमो नित्यं वितस्तादिभ्य एव च चतुर्दशेभ्यो दीर्घाभ्यो धरणीभ्यो नमो नमः नमो धात्रे विधात्रे च छन्दोभ्यश्च नमो नमः सुरभ्यैरावणाभ्यां च
नमो भूयो नमो नमः नमस्तथोश्चैव हि भवसे ध्रुवाय च नमो नमः नमोस्तु धन्वन्तरये शस्त्राभ्यां नमो नमः विनायक कुमाराभ्यां विघ्नेभ्यश्च नमः सदा शाखाय च विशाखाय नैगमेयाय वै नमः नमः स्कन्दग्रहेभ्यश्च स्कन्दमातृभ्य एव च ज्वराय रोगपतये भस्मप्रहरणाय च ऋषिभ्यो वालखिल्येभ्य केशवाय नमः सदा अगस्त्ये नारदाय व्यासादिभ्यो नमो नमः अप्सरेभ्यो सोमपेभ्यो देवेभ्यश्च नमो नमः असोमपेभ्यश्च नमस्तु सितेभ्यो नमः सदा आदित्येभ्यो नमो नित्यं द्वादशभ्यश्च सर्वदा एकादशभ्यो रुद्रेभ्यस्तत्पस्विभ्यो नमो नमः नमो नासत्य दस्त्राभ्यां श्रीभ्यां नित्यमेव हि साध्येभ्यो द्वादशभ्यश्च पौराणेभ्यो नमः सदा एकोनपञ्चाशते च मरुद्भयश्च नमो नमः शिल्पाचार्याय देवाय नमस्ते विश्वकर्मणे अष्टभ्यो लोकपालेभ्यः शानुगेभ्यश्च सर्वदा आयुधेभ्यो वाहनेभ्यो वर्मभ्यश्च नमः सदा आसनेभ्यो दुन्दुभिभ्यो देवेभ्यश्च नमः सदा दैत्यराक्षसगन्धर्व पिशाचेभ्यश्च नित्यशः पितृभ्यः सप्तभेदेभ्य प्रेतेभ्यश्च नमः सदा सुसूक्ष्मेभ्यश्च देवेभ्यो भावगम्येभ्य एव च नमस्ते बहुरूपाय विष्णवे परमात्मने अथ किं बहुनोक्तेन मन्त्रेणानेन वार्चयेत् प्राङ्मुखो विप्रान् देवानुद्दिश्य पूर्ववत् अथवा किमत्र विस्तरेण ब्राह्मणेनेव देवतोद्देशेन पूजयेदित्यर्थः पूर्वमन्त्रः अर्घ्यैः पुष्पैः च धूपैः वस्त्रमाल्यैः शरदकं शरोमाञ्चं हृदरोमा सन्नर्चयेदित्यर्थः धनधान्यानुविभर्वैर्दक्षिणाभ्यश्च सर्वदा इतिहासपुराणानां प्रवृत्तश्च द्विजोत्तमान् कालज्ञान वेदवेदाङ्ज्ञान् भृत्या सम्बन्धि बान्धवान् अनेनैव तु मन्त्रेण स्वाहां तेन पृथक् पृथक् यविष्ठायाग्नये होमः कर्तव्यः सर्वतुक्ते वेदविचक्षुषि दत्त्वा स्थाने प्राधानिके सदा यविष्ठाय श्रेष्ठाय वेदविद्वेदोक्तविविधिज्ञः मदनरत्ने तु वेदवदित पठित्वा वेदोक्तविधिनेति व्याख्यातम चक्षुषी आज्यभागो प्राधानिके स्थाने होमारंभे ततः कुर्याद् मंगलारभणं नरः।